हरिः ॐ मा उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासहवांश्चाभियुगवाच विक्षेपः स्वाहा। अग्निगं हृदयेनाशनिगं हृदयाग्रेण पशुपतिं कृत्स्नहृदयेन भवं जगना सर्वं मदस्नाभ्यामीशानमन्युना महादेवमन्तः परेशयेन ग्रन्देवं बलिष्ठना वसिष्ठहनुः शृङ्गेन कोश्याभ्याम् उग्रल्लोहितेन मितरागं सौव्रत्येन रुद्रं दौर्व्रत्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भावस्य कण्ठ्यगं रुद्रस्यान्तः पार्श्वभ्यं महादेवस्य जक्रीशरवस्य वरिष्ठोः पशुपतेः पुरीतत।